मनसा सततं स्मरणीयम् वचसा सततं वदनीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् मनसा सततं स्मरणीयम् वचसा सततं वदनीयम् लोकहितं मम करणीयम् लोकहितं मम करणीयम् न भोगभवने रमणीयम् न च अस्तु भगिनि भवत्याः नाम मम नाम वनिता अहं प्रथमेन दृष्टयामि किमर्थं विशेषः किमपि अस्ति वा भवान् अध्यापकः खलु आं सत्यं भवान् किं पाठयति अहं चित्रकलाविषयं पाठयामि ओहो चित्रकला निपुणः अस्ति सत्यं किं किं लिखति भवान् अहं मदकरिः सर्पः परिसरवातावरणः चित्रकलाः सम्यक् अस्ति तत्र चित्र अस्ति किल सरस्वती चित्र अहमेव लिखामि सत्यं सम्यक् भगिनि भवतः कार्यं किं भवत्याः कार्यं किम् अहं संस्कृतं पाठयामि कथं पाठयति भगिनि कथम् इत्युक्ते संस्कृतभारती इति एका संस्था अस्ति प्रतिवर्षं सम्भाषणशिबिरं चालयन्ति 10 दिनात्मक सम्भाषणशिबिरम् अहं तत्र गतवती तत्र बहु सम्यक् रूपेण सम्भाषणं चालितवन्तः बहु सम्यक् रूपेण सर्वे कृतवन्तः प्रशिक्षणवर्गमध्ये शुल्कमस्ति किमपि अस्ति वा शुल्कम् इति नास्ति किन्तु शुल्कं न स्थापनीयं चेत् जनाः न आगच्छन्ति अतः किञ्चित् शुल्कं तत्र जनाः वार्तालापं किम् इत्युक्ते संस्कृतं बहु कठिनं संस्कृतं बहु निपुणम् इति सर्वे उक्तवन्तः तत्कारणार्थम् अहं किञ्चित् संस्कृतमध्ये विराजं संस्कृतं कठिनं नास्ति किन्तु जनाः चिन्तितवन्तः बहु कठिनम् इति संस्कृतभारती तदर्थमेव सरलरीत्या संस्कृतं पाठयन्ती अस्ति कुत्र पाठयन्ति भगिनि देशे अपि पाठयन्ति अहमपि आगच्छामि भवान् आगच्छतु अवश्यं मम नाम लिखितम् अस्तु भवतः नाम अस्तु गिरीशः भवान् गिरीशः सत्यं कथमस्ति कुतः आगतवती भवती गिरिजा वा गिरिजा जानामि भवती दृष्टवती शिवमोग्गनगरे वा अहम् इदानीम् आगतवती शिवमोग्गनगरं भगिनि गिरिजा इति कथं जानाति भवती एवमेव उक्तवती भवती किं पाठयति कन्नडभाषा बहु सम्यक् अस्ति बहु सरलमस्ति बहु सुन्दरं भगिनि इतोपि मम मित्रः इति गौतमराजा इति कुत्र अधीतवान् गणितं कुत्र अधीतवान् गणितं गणितशास्त्रज्ञः तत्कारणार्थं भवतः शालायां किञ्चित् अनुलेपना मम शालामध्ये एषः प्रवेशं करोति किन्तु तत्र मम कक्षे छात्राः
स्ट्रिक्ट् शिक्षिका अस्ति। अहमपि संस्कृतशिबिरं कर्तुम् आगच्छामि। निश्चयेन आगच्छति। परन्तु संस्कृतकठिनं इदं वयं वदामः चेत् चतुर्थी विभक्ति अर्थमेव तत्र भवति। अतः षष्ठी विभक्ति सामान्यतः सुलभाय भवति। अतः तदुपयुज्य कृते संयोज्य इति वदामः चेत् चतुर्थी विभक्ति प्रयोगरीत्या एव भवति। अतः तदपि ಇದಾಯ್ತಾ ರಾಮ ಪಾಸ್ಯದಲ್ಲಿ ಕಾಮ ಕೊಟ್ಟಾಯಿತು. ಅದಕ್ಕೆ ಯಾವುದೇ ಒಂದು ಶ್ಲೋಕಗಳನ್ನು ಕೇಳಬೇಕಾದ್ರೆ ಉಚ್ಚಾರಣೆಗಳನ್ನು ಸರಿಯಾದ ರೀತಿಯಲ್ಲಿ ಗಮನಿಸಿ. ಯಾರು ಅದನ್ನ ಆ ರೀತಿ ಹೇಳ್ತಾರೆ? ಇಲ್ಲಿ ನಮ್ಮ ಕನ್ನಡ ಬುಕ್ಕಲ್ಲಿ ವಿಷ್ಣು ಸಹಸ್ರನಾಮ ಬಿಡ್ತಾರೆ, ಅಲ್ಲಿ ಯಾಕೆ ಹೇಳಲ್ಲ, ಮಿಕ್ಕಿದೆಲ್ಲ ತಗೊಂತಾರೆ. ಅದನ್ನ ಸರಿಯಾದ ರೀತಿಯಲ್ಲಿ ಶ್ಲೋಕಗಳನ್ನು ಗಮನಿಸಿದಾಗ ಸಂಸ್ಕೃತ ಕೊಂಡೋಗುತ್ತೆ. ಈಸಿ. ನಾವು ಪಿಕ್ ಮಾಡುವಂತ ಗುಣಲಕ್ಷಣಗಳಿರಬೇಕು. ಇವಾಗ ಒಂದು ಉದಾಹರಣೆಗೆ ಅಂಶಕ್ಷೀರ ನ್ಯಾಯ ಅಂತ ಒಂದು ಉಂಟು. ಅಂಶಕ್ಷೀರ ನ್ಯಾಯ ಅಂದ್ರೆ ಹಂಸದ ಮುಂದೆ ಹಾಲು ನೀರನ್ನು ಮಿಕ್ಸ್ ಮಾಡಿ ಇಟ್ಟಾಗ ಹಂಸ ಏನ್ ಮಾಡುತ್ತೆ? ಹಾಲು ಮಾತ್ರ ಬಿಟ್ ಮಾಡುತ್ತೆ, ನೀರು ಬಿಟ್ಬಿಡುತ್ತೆ. ವಿಷಯ ಏನು ಅಂತಂದ್ರೆ ಯಾವುದರಲ್ಲೇ ಆಗಿರಲಿ ಒಳ್ಳೆದನ್ನ ಮಾತ್ರ ಪಿಕ್ ಮಾಡುವಂತ ಕೆಪಾಸಿಟಿ ನಮ್ಮಲ್ಲಿ ಇದ್ದಾಗ ಒಳ್ಳೆದನ್ನ ಬಿಟ್ಬಿಡುತ್ತೆ. ಅದು ಬಿಟ್ಬಿಟ್ಟು ಬೇಡದನ್ನೇ ನೆಗೆಟಿವ್ ಪಿಕ್ ಮಾಡಿದಾಗ ಅದು ಬರೋದಿಲ್ಲ. ನೀವು ಮಧ್ಯ ಮಾತಾಡ್ತೀರಾ? ಆ ರೀತಿ ಗೊತ್ತಾಯ್ತಾ? ಆ ರೀತಿ ಇದ್ದಾಗ ಜೀವನ ಸುಖವಾಗಿದೆ. ಧನ್ಯವಾದ. ರಾಮನಾಥ ಪುರೋಹಿತ ಅನುನಾಸಿಕ ವೆಟ್ಟೆನಾಡಿ. ಗೊತ್ತಾಯ್ತಾ? ಧನ್ಯವಾದ ಪ್ರತಾಪ್ ಮಹೋದಯ. षट्कारकाणि सन्ति. संबोधने ಆಗ್ತಿಲ್ಲ. प्रथम विभक्ति प्रथम अत्रैव आगच्छति कर्तृकारक. अत्र एकं सूत्रम् आगच्छति. प्रातिपदिकार्थलिङ्गपरिमाणमात्रे वचन इति. परिमाणवचनमात्रे प्रथमा इति. अत्रैव सम्बोधनमपि प्रथमा विभक्तौ एव भवति. हे राम, हे कृति इति सम्बोधना, परन्तु कृति इति विलम्बितसूत्र वामनरूपमहेश्वरपुत्र विघ्नविनाशकपाद नमस्ते मूषकवाहन मोदकहस्त चामरकर्णविलम्बितसूत्र वामनरूपमहेश्वरपुत्र विघ्नविनाशकपाद नमस्ते पाद नमस्ते पाद नमस्ते. धन्यवादाः भगिन्यः. इदानीं सुमना भगिनी अतिथीनां स्वागतं श्री गुरुभ्यो नमः. सर्वेभ्यः नमस्कारः. शुभ सायं. प्रथमतः वेदिकायाम् आसीनः श्रीनिधि महोदयस्य स्वागतं. सः पूर्वतन तरुणोदय संस्कृतसेवा संस्थायाः अध्यक्षरूपेण कार्यं कृतवान्. संस्कृतभारत्याः ज्येष्ठकार्यकर्ता अस्ति. संस्कृतभारत्याः दक्षिणप्रान्तस्य गणसदस्यः अपि अस्ति. तस्मै सर्वेषां परतया स्वागतं व्याहरामि. अनन्तरं तरुणोदय संस्कृतसेवा संस्थायाः अपि च संस्कृतभारत्याः अध्यक्षः टी.वी. नरसिंहमूर्तिमहोदयस्य कृते सर्वेषां परतया स्वागतं व्याहरामि. तरुणोदय संस्कृतसेवा संस्थायाः प्रधानकार्यदर्शिः विजयेन्द्रराव महोदयस्य कृते सर्वेषां परतया स्वागतं व्याहरामि. समागताः सर्वेषां कृते स्वागतं व्याहरामि. मञ्चे विराजमानः मान्य श्रीमहोदय, अत्र उपस्थिताः सर्वे कार्यकर्तारः,
किं वदामि इति चिन्तनं अन्यत्र उपविश्य बहु वदामि वेदिकायाम् उपवेशनमेव बहु कष्टं मम वदनम् इतोपि कष्टं परन्तु अहम् एकं विषयं वक्तुम् इच्छामि प्रथमतः मत्तूर् शिरिडि महोदय एषः सह्याद्रिमहाविद्यालये वाणिज्य उपन्यासकः आसीत् इदानीं निवृत्तः प्रान्तगणसदस्यः अपि आसीत् संस्कृतभारत्याः भिन्नभिन्नदायित्वं स्वीकृत्य इदानीम् अस्माकं कृते मार्गदर्शनं कुर्वन् अस्ति शिवमोग्गनगरे 1987 मध्ये 86-87 मध्ये एषः एकं शिबिरं चालितवान् 10 दिनस्य संस्कृतसम्भाषणं शिबिरं तदा एकघण्टा नासीत् घण्टाद्वयं प्रतिदिनं घण्टाद्वयं 10 दिनपर्यन्तम् आगन्तव्यमेव एकदिनमपि आब्सेण्ट् न भवितव्यं तावत् कण्डीशन् आसीत् मम मित्रम् एकं गोपीनाथः इति अस्ति आसीत् इदानीम् अस्ति सः मां प्रेरितवान् शिबिरम् आगच्छतु इति अहं तु संस्कृतं कुत्रापि न पठितवान् मम ज्ञानं नास्ति नागच्छामि इति उक्तवान् हे मास्तु शिरडि शिबिरं स्वीकृत्य आगच्छति इति सः उक्तवान् तेन साकं कोलाहलः भवतु भवति अनन्तरं चालेञ्ज् रूपेण सः उक्तवान् भवान् 10 दिनेषु संस्कृतेन भाषणं करोति तावत् भवतः कृते ज्ञानं लभ्यते आगच्छति इति उक्तवान् अस्तु अहं पश्यामः ई संस्कृतजनाः किं कुर्वन्ति इति द्रष्टुं वा गच्छामः इति अहम् एतस्य शिबिरं प्रविष्टवान् बहु सम्यक् आसीत् तस्य शिबिरं 1987 मध्ये तस्य शिबिरं प्रविष्ट्वा एतावत् पर्यन्तमपि अहं विरामं न स्वीकृतवान् तावत् सम्यक् सः पाठितवान् शिक्षणं दत्तवान् तस्य शिबिरस्य वैशिष्ट्यं तथा अस्ति शिरडि महोदयस्य तस्मिन् दिने अनन्तरं द्वितीयवर्गस्य एतद् अभवत् सम्भाषणशिबिरमिति तत्रापि अहम् इदानीं सामान्यतः तस्य किञ्चित् ह्रासः भवति इदानीं भवन्तः आगत्य भवन्तः एव चिन्तयित्वा एतादृशज्योतिं इतोपि उज्ज्वलरीति कर्तुं प्रयत्नं कुर्वन्तु इति मम एकं विज्ञापनमस्ति तदर्थं बहु प्रयासः कुर्वन्ति सः धनव्ययं करोति समयव्ययं करोति ज्ञानं व्ययं करोति सर्वमपि करोति किल अतः इदानीम् अद्य समारोपः इति मा चिन्तयतु कार्यक्रमस्य समारोपः संस्कृतस्य न प्रति कार्यक्रमेपि संस्कृतस्य अस्माकं दायित्वम् अधिकं भवति इदानीं यथा पूर्वं वयं नागतः तथा नास्मः वयं समाजे इति प्रार्थयामि। मञ्चे विराजमानः मित्रं विजेन्द्र तथैव संस्कृतभविष्य निर्मातृगणः सहकारिणः यद्वक्तव्यं मया आसीत् विजेन्द्रः प्रायः 90% उक्तवान् अस्ति अतः अधिकं समयं न स्वीकरोमि कियत्पर्यन्तम् इति वदति चेत् सांस्कृतिककार्यक्रमः अस्ति
कार्यक्रमः अस्तु चिन्ता मास्तु सार्धपञ्चवादनपर्यन्तम् अनन्तरं कुर्मः पञ्चनिमिषं वदामि वा? अय्यो तर्हि मया अधिकं क्षम्यतां भवतः यद् वक्तव्यं प्राक्टिकल् उक्तवान् अस्ति। संस्कृतपण्डितानां पुरतः गत्वा स्थातुमपि अस्माकं अर्हता नास्ति, परन्तु भगवतः चिन्तनमेव भिन्नमस्ति। अस्माकम् अपेक्षया एतस्मिन् देशे स्वजीवनं त्यक्त्वा शास्त्ररक्षणं कृतवन्तः, वेदरक्षणं कृतवन्तः, तान् सर्वान् एतादृशकार्यं करोतु इति न प्रेरितवान्, न चितवान्। अस्माकं पौनःपुन्येन भगवान् अस्मानेव एतस्मिन् कार्ये योजितवान् अस्ति। वयं संस्कृतक्षेत्रे सः उक्तवान् आयेपि न जानामि इति, अहमपि तादृशः एव आसम्, परन्तु सत्पुरुषाणां सङ्गेन सतां सङ्गेन कीटोपि देवस्य शिरसि आरोहति। पुष्पस्य अन्तः कीटः भवति चेत् वयं पुष्पं पूजनं कुर्मः, कीटस्य पूजनं न कुर्मः, वयं कीटं समर्पयामः वा? परन्तु पुष्पेन सह अस्ति इति कारणतः भगवतः शिरसि सः अपि गच्छति, पादं गच्छति। अतः संस्कृतज्ञानां तादृश समर्पितचित्तानां साकं किञ्चित् एकं पदद्वयं स्थापयितुं जीवने अवकाशः सामर्थ्यं ददामि, शक्तिमपि ददामि, परन्तु तस्य उपयोगः अस्माकं हस्ते अस्ति। प्रथमं तावत् अस्माकं कर्तव्यम् इत्युक्ते संस्कृतक्षेत्रे कार्यं करोतु इति अस्माकं प्रेरणां दत्वा एतस्मिन् क्षेत्रं प्रति आनीतवती सा भगवती। तदर्थं प्रथमं कर्तव्यं संस्कृतक्षेत्रे श्रमः। द्वितीयं सङ्घटनेन सह वयं सम्बद्धाः। संस्कृतभारती सङ्घटनमस्ति, तेन सह वयं सम्बद्धाः। अतः अस्माकं पृष्ठतः सङ्घटने ये समर्पितचित्ताः कार्यं कृतवन्तः, तेषां समर्पणस्य तपः आचरितवन्तः, तस्य फलमपि अस्माकं पृष्ठतः अस्ति। सधैर्यं गच्छामः, चिन्ता मा करोतु। परन्तु चिन्तनीयः विषयः अपि एकः अस्ति। संस्कृतं वयं वदामः, वयं यद् वदामः तदेव संस्कृतं न। वेदिकायाम् आसीनः श्रीनिधि महोदयस्य कृते वन्दनं समर्पयामि। तथा प्रधानः कार्यदर्शी विजेन्द्रराव महोदयः, तस्मै अपि अहं वन्दनं समर्पयामि। समागतां सर्वेषां कृते वन्दनं समर्पयामि। धन्यवादः। कमले आगच्छतु। हरि ओं भगिनि, उपविशतु भगिनि, उपविशतु। कथमस्ति भवती? सम्यक् अस्मि, भवती कथमस्ति? अहमपि सम्यक् अस्मि, उपविशतु भगिनि। सत्यं प्रायः दशवर्षाणाम् अनन्तरं वयं मिलितः किल? भगिनि, भवतीं दृष्ट्वा अतीव प्रसन्ना अस्मि अहम्। अहमपि सन्तोषम् अनुभवामि। कथमस्ति जीवनम्? अस्ति जीवनं मम। किमर्थं तदा उक्तवती? केन उक्तवती? भवत्याः पुत्रः कथमस्ति? पुत्राः सर्वे उत्तम उद्योगे सन्ति। प्रथमः वैद्यकार्यं करोति, द्वितीयः अभियन्तः अस्ति, तृतीयः विश्वविद्यालये कार्यम् अध्यापकरूपेण कार्यं कुर्वन्ति। तर्हि पुनः का चिन्ता भवत्याः? किं तेषां विवाहः जातः? त्रयाणामपि विवाहः जातः भगिनि। तर्हि स्नुषा कुत्र सन्ति? स्नुषा सर्वे अन्ते अस्ति। तर्हि इदानीं भवत्याः कार्यमेव न स्यात्, यथा त्रयाणां तिस्रः स्नुषः स्तः खलु? भगिनि, तद् महती एका कथा। मम कष्टं कथं वर्णयामि अहं? किमर्थं तदा भवति? किं सञ्जातं? प्रथमपुत्रस्य पत्नी गुजरात् प्रदेशीया, द्वितीयपुत्रस्य पत्नी मुम्बैनगरीया, तृतीयपुत्रस्य पत्नी केरलीया। येन सौभाग्यं, भवत्याः सौभाग्यं। किं सौभाग्यं भगिनि? एककस्य भाषा अन्यभाषा एव। तासां भाषा अहं न जानामि, मम भाषा ते ताः न जानन्ति। अस्माकं गृहे
वा आह्वय स्मशामि इदानीम् आह्वयामि भवती एव पश्यतु नन्दिनी भो नन्दिनी मूकता अस्ति शुम माजी शुम जोइए पश्यतु इदानीं कथम् उक्तवती आह्वयामि पश्यतु रुक्मिणी ओ रुक्मिणी काय सासूबाई कसाला बोलवा लागले काहीतरी पाहिजे काय अत्यशुष्णाम् आह्वयामि भवती एव पश्यतु विजये भो विजये अम्मे ಎಂತ ಮೇಡಂ ಕಾಫಿ ಹಾಕಿ ಕೊಡ್ತೀರಾ ಇವರು ಸಕಲ मम कथमस्ति इति मम गृहे भाषते एते सम्भाषणशिबिरं प्रेषयतु तदनन्तरं सर्वे संस्कृतेन वदिष्यामि भवती शिबिरं गतवती किल अहं ज्ञातवती किल तत्र एकं गीतमासीत् किल संस्कृतेन सम्भाषणं कुरु सर्वस्य परिवर्तनं कुरु वयं सर्वे संस्कृतं जानीमः पश्यतु कमले किमपि न उक्तवत्याः भवती अपि जानाति शिबिरं मध्ये अस्ति सर्वे सम्भाषणं संस्कृतेन कुर्मः संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु यत्र यत्र गच्छसि तत्र तत्र संस्कृतं यत्र यत्र गच्छसि तत्र तत्र संस्कृतं संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु धन्यवादः हरि ओम सर्वेभ्यः नमस्कारः शुभं सायं पूर्वम् अहं कुत्रापि शिबिरं न गतवती अहं प्रथमं संस्कृतभवनकार्यागारे अत्र आगतवती इदानीं संस्कृतकार्यागारे आगत्य बहु संस्कृतपदानि ज्ञातवती श्रीमान् नरसिंहमहोदय श्रीनिधिमहोदय बहु सम्यक् रूपेण पाठं पाठितवान् भगिन्यः अपि पाठं सम्यक् कृतवत्यः अत्र आगत्य अहम् अपि सर्वेभ्यः नमस्कारः तत्र उपविष्टवन्तः मम नमस्कारः मह्यं संस्कृतं ज्ञातुं बहु इच्छा अस्ति चिन्तयित्वा बहुवर्षः जातः शिवमोग्गा संस्कृतिभारती द्वारा परिचयः